व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्ननघमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति मुखपुटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति मुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य व्याख्यानं प्रचलति। तत्रापि साम्प्रतं यूनिलुक इति सूत्रविषये व्याख्यानं वर्तते। इतः पूर्वं तत्र कुत्र एतस्य सूत्रस्य किं प्रयोजनम् इति विषये तत्र बहुविचारः सञ्जातः। अनेकानि प्रयोजनानि तत्र दत्तानि। तस्मिन् एव प्रयोजनविषये साम्प्रतं भाष्यकारः लिखति, एवं तर्हि आणण्यौ सर्वत्र प्रयोजनम्। अर्थात लुक विषये अण प्रत्ययस्य विषये ण्यौ प्रत्ययस्य विषये एतस्य यूनिलिखित सूत्रस्य प्रयोजनं सर्वत्र वर्तते। यथा गुलुचिकायनः अपत्यं माणवकः ग्लौचुकायनः। ग्लौचुकायनस्य यूनः छात्राः ग्लौचुकायनाः। अत्र एवं वर्तते, गुलुचुकायने अत्र गुलुचुकायन इति शब्दः वर्तते। अत्र गुलुचुक शब्दात् अत्र फीय प्रत्ययः, तो फी प्रत्यय कृते सति अत्र गुलुचुकायनी इति रूपं भवति। तो गुलुचुकायनेः गोत्रापत्यम् इति विग्रहे यदा अण् प्रत्ययः भवति तदा ग्लौचुकायनः इति रूपं जायते। अनन्तरं गुलुचुकायनस्य युवापत्यम् इति विग्रहे यः अण् प्रत्ययः भवति तत्र ग्लौचुकायनस्य छात्रः इति विषये अत्र यः अण् प्रत्ययः तस्मिन् परे अत्र अण् प्रत्ययस्य लोपः भवति। एवमेव तत्र ण्यश्च अर्थात् ण्यौ प्रत्यय विषयेपि तत्र चर्चा समागता वर्तते। ण्यश्च कापिञ्जलाद्यर्थम् अर्थात् कापिञ्जलादि ये शब्दाः सन्ति तेषां विषये ण्यौ प्रत्ययस्य विषये तत्र प्रयोजनं वर्तते। कापिञ्जलादेः अपत्यम्, तो अत्र कापिञ्जलादि इति शब्दः वर्तते। कापिञ्जलादेः अपत्यं माणवकः इति विग्रहे अत्र ण्यौ प्रत्ययः भवति। तेन कापिञ्जलाद्यः इति रूपं जायते। अनन्तरं कापिञ्जलाद्यस्य युवापत्यम् इति विग्रहे यः अत्र प्रत्ययः ण्यौ प्रत्ययः वर्तते तस्य ण्यौ प्रत्ययस्य लोपः भवति। अत्र कापिञ्जलाद्यस्य छात्राः इति विषये तेन ण्यौ प्रत्ययस्य लोपे सति अण् प्रत्यये कृते सति कापिञ्जलादाः इति रूपं जायते। अत्र कपिञ्जलादिः इति शब्दे अपि ज्ञातव्यं वर्तते। वस्तुतः शब्दः वर्तते कपिञ्जलाद इति। तो कपिञ्जलादस्य गोत्रापत्यम् अत्र कापिञ्जलादिः इति भवति। अनन्तरं कापिञ्जलादेः युवापत्यम् अत्र कापिञ्जलाद्यः इति भवति। यतोहि कुर्वादिभ्यो ण्य इति सूत्रत्र ण्य प्रत्ययः जायते। तस्य लुकि अत्र कृते सति अत्र इञश्च इति सूत्रेण अण् प्रत्ययः भवति, अन्यथा अत्र छ प्रत्ययः स्यात्। तो एवं अत्र प्रयोजनं यूनिलिखित सूत्रस्य अत्र दत्तं वर्तते। अग्रे तत्र वार्तिकम् अस्ति, प्राग्दिव्यतोऽधिकारे यूनः वृद्धवत् अतिदेशः। अर्थात प्राग्दिव्यतः इत्यधिकारे यः युवापत्यं यद् वर्तते तत्र वृद्धवत् अतिदेशः भवति, अर्थात वृद्धवत् भावः भवति। युवा वृद्धवत् भवति इति वक्तव्यम्। अर्थात युवा प्रत्ययः यः भवति सः तस्य वृद्धवत् भावः भवति। प्रश्नः भवति, वृद्धवत् भावस्य प्रयोजनं किं वर्तते?
किमर्थम् अत्र वृद्धभावः विधीयते इति विषये अत्र प्रश्नः। तस्मिन् विषये भाष्यकारः कथयति यत् गार्ग्याणानां समूहः गार्ग्यायणकम् इति वर्तते। तात्पर्यम् एवं भवति, अत्र गर्गस्य गोत्रापत्यं गार्ग्यः, तत्रैव तत्र गर्गस्य अनन्तरापत्यं गार्ग्यः, गर्गादिभ्यो तत्र य इति प्रत्ययः भवति। अनन्तरं तत्र गार्ग्यशब्दात् गर्ग्यादिभ्यो तत्र गार्ग्यस्य गोत्रापत्यं या गर्गस्य गोत्रापत्यम् इति विग्रहे अत्र तत् गार्ग्यस्य गोत्रापत्यम् अत्र गार्ग्यायणः इति भवति। ययोश् इति सूत्रेण अत्र प्रत्ययः भवति। प्रत्ययः अत्र गार्ग्याणानां समूहः इति विषये अत्र वुञ् प्रत्ययः भवति, तेन गार्ग्यायणकम् इति जायते। गार्ग्यायणानां किञ्चित् गार्ग्यायणकम्, गार्ग्यायणो भक्तिः अस्य इति गार्ग्यायणकः। अत्र गोत्राश्रयः वुञ् प्रत्ययः यथा स्यात् एतदर्थम् अत्र वृद्धवद्भावः करणीयः वर्तते। अत्र वृद्धवद्भावः भवति इत्यस्य तात्पर्यं किं वर्तते? वृद्धवद्भावः अर्थात् गोत्रवद्भावः भवति। यद्यपि समूहार्थे अत्र प्रत्ययः गार्ग्याणां समूहः, तथापि वृद्धवद्भावः भवति। गोत्रसंज्ञायाः युवसंज्ञायाः बाधित्वात् अत्र गोत्राश्रय कार्यस्य स्थितिः न स्यात् इति कृत्वा अत्र गोत्रवद्भावः भवति। वृद्धवद्भावः इत्यस्य तात्पर्यं वर्तते गोत्रवद्भावः। अत्र किं भवति, यथा गार्ग्यायणानां समूहः गार्ग्यायणकम् इत्यस्य किं स्वरूपम् इति विषये उच्यते। गर्गस्य अनन्तरापत्यं गोत्रं या गर्गस्य अपत्यं गोत्रं गर्गादिभ्यो इति तेन ञ प्रत्ययः। तदन्तात् तत्र गर्गस्य युवापत्यम् इति विग्रहे अत्र ययोश् इति सूत्रेण फक् प्रत्ययः भवति, तेन गार्ग्यायणः भवति। गार्ग्यायणां समूहः इति विषये तत्र गोत्रोक्षोष्ट्रो रब्र इति सूत्रेण अत्र वुञ् प्रत्ययः भवति। एवम् इदमर्थे अत्र गोत्रचरणाद् वुञ् इत्यपि वुञ् प्रत्ययः भवति। एवं सोऽस्य भक्तिः इत्यर्थे गोत्रक्षत्रियाख्येभ्यो बहुलं वुञ् इति सूत्रेण वुञ् प्रत्ययः भवति। तेन गार्ग्यायणकम् अर्थात् गार्ग्याणां समूहः इति विग्रहे यदा गोत्रोक्षोष्ट्रो रभ्र इति सूत्रेण वुञ् भवति तदा गार्ग्यायणकम् इति भवति। अनन्तरं तत्र इदमर्थे गोत्रचरणात् वुञ् इति भवति, तत्र गार्ग्याणां समूहः गार्ग्यायणकम् इत्यपि भवति। अनन्तरं गार्ग्यायणो भक्तिः अस्य इति विषये अत्र गोत्रक्षत्रियाख्येभ्यो बहुलं वुञ् इति सूत्रेण वुञ् तत्रापि गार्ग्यायणकः भवति। अर्थात् त्रिषु अर्थेषु अत्र वुञ् प्रत्ययः पूर्वं गार्ग्याणां समूहः इति समूहार्थे अत्र भवति। तत्र गोत्रोक्षोष्ट्रो रभ्र इति सूत्रेण इदमर्थे गोत्रचरणात् वुञ् इत्यनेन वुञ् प्रत्यति। भक्तित्यर्थे अत्र गोत्रक्षत्रियाख्येभ्यो बहुलं। तात्पर्यम् इदं वर्तते, गर्गस्य गोत्रापत्यं गार्ग्यः, गार्ग्यस्य युवापत्यं गार्ग्यायणः, ययोश्च इति सूत्रेण फक् प्रत्ययः यथा पूर्वमुक्तम् अस्माभिः। अनन्तरं गार्ग्यायणानां समूहः गार्ग्यायाणां इदं गार्ग्यायणः भक्तिः अस्य इति त्रिषु स्थलेषु अत्र वुञ् प्रत्यय विधायकं सूत्रं सर्वत्र भिन्नं भिन्नं वर्तते इत्येव विचारः वर्तते। अग्रे तावत् भाष्यकारस्य कथनं वर्तते, यदि वृद्धवत् अतिदेशः क्रियते औपगवेः यूनः छात्रः औगवीयः इति इयः गोत्रे इत्यण प्राप्नोति। अत्र एकः दोषः अत्र दत्तः वर्तते। यथा उपगोः गोत्रापत्यम् औपगवः इति सूत्रं वर्तते। अनन्तरं तत्र औपगव इति शब्दात् अत्र औपगवस्य युवापत्यम् इति विग्रहे यदा प्रत्ययः क्रियते
अत इय सूत्रेण इय प्रत्यय तदा यूनि लुकि सूत्रेण अत्र अण प्रत्ययस्य लोपः भवति। अतएव अत्र उच्यते यत् औपगवेः यूनः छात्राः इति विग्रहे औपगवीयाः इति इयः गोत्रः अर्थात इयस्य इति सूत्र गोत्रापत्य अत्र अण न प्राप्नोति, अत्र अण प्राप्नोति। वस्तुतः इष्यते तत्र 6 प्रत्ययः किन्तु तत्र अण प्रत्ययः प्राप्यते इयस्य सूत्रेण। अतएव अत्र प्रदीपकाराः लिखा सति अतिदेशे यूनिलिक इत्यस्य प्रत्याख्यानात् इयः लुगभावात् वृद्धवत् अतिदेशात् इयस्य इति अण प्रसंग इष्यते 6 प्रत्ययः किन्तु अत्र वृद्धवति देशे कृते अत्र अण प्रसंगस्य इयस्य इति सूत्रेण इति आशयः। एतस्मिन् विषये अत्र किञ्चित् वक्ति नागेशभट्टः सः प्रत्याख्यानात् इति विषये किञ्चित् स्वकीयम् अरुचिं सूचयति। किं कथयति सः? इदं चिन्त्यं कार्यातिदेशे तत्प्रत्याख्यानः सम्भवः। यतो हि अतिदेशः द्विविधः, कार्यातिदेशः शास्त्रातिदेशः। तो कार्यातिदेशे प्रत्याख्यान तत्र न प्रत्याख्यानं न भवन्ति, अन्यथा कापिञ्जलाद इत्यस्य असिद्धिः स्यात्। क्षम्यतां, तत्र कार्यातिदेशः अर्थातिदेशः। तो अर्थातिदेशानुत्पत्त्यतिदेशयोर्वक्ष्यमाणत्वेन इदानीं तद्भावात् अर्थातिदेशस्य तात्पर्यं किं भवति? तत्र तस्य अनुत्पत्तिरेव भवति, अर्थात् तत्र उत्पत्तिरेव न भवति इत्यर्थः। तो कार्यातिदेशानुत्पत्त्यादिदेशयोः कार्य अर्थातिदेश अथवा अनुत्पत्त्यातिदेश तत्र कार्य तस्य तत्र स्थितिरेव नास्ति इति यत् तस्य विषये यत् अग्रे तत्र विवेचनं भविष्यति। तत्र अर्थातिदेशस्य अनुपत्तिरूप आदे तत्र अतिदेशस्य च अत्र विचारः एव नास्ति। तत्र अत्र स्थितिर्नास्ति इति कृत्वा तयोः उपस्थितिः न भवितुमर्हति। अतः प्रत्याख्यानिति कथनं तत्र उचितं नास्ति। तस्मात् लुक्ये प्रत्ययलक्षणेन इयन्तत्वात् अणप्रसंगः इति भाष्याशयः। तर्हि इयस्य प्रसंगः कथं स्यात्? उच्यते तस्मात् लुकि अपि प्रत्यय लुकि सत्यपि यतो हि प्रत्ययो प्रत्ययलक्षणम् इति सूत्रस्य अनित्यत्वज्ञापनात् तेन अत्र इयश्च इति सूत्रेण तत्र इय प्रत्ययः लुक्तः लुक् वर्तते यस्य तस्यापि अत्र प्रत्ययलोपे प्रत्ययक्षणेन आदाय इयश्च इति सूत्रेण अणप्रसंगः भवति। एवं रूपेण कैयटकथनस्य अत्र प्रत्याख्यानं कृतवान् तत्र नागेशः। अग्रे तावत् कश्चन अन्यः एकदेशी विचार्यते तस्मिन् विषये। यदि पुनः युवा वृद्धवत् इत्यनेन अनुत्पत्तिरतिदिश्येत कथं पुनर्युवा वृद्धवत् इत्यनेन अनुत्पत्तिः शक्या निर्देष्टुं? तत्र प्रश्नः भवति। भवतु नाम कार्यातिदेशः न भवितुमर्हति, तर्हि अनुत्पत्तिरूपे एव तत्र अतिदेशः स्यात्। तत्र प्रश्नस्य उपरि प्रश्नः भवति कथं पुनः युवा वृद्धवत् इत्यनेन अनुत्पत्तिः शक्या निर्देष्टुं? वृद्धवत् इति कथनेन अनुत्पत्तिः कथं तत्र निर्देष्टुं शक्या इति विषये तत्र प्रश्नः जातः। उच्यते वति निर्देशः अयं तेन तुल्यं क्रिया चेद्वति इति सूत्रेण अत्र वति प्रत्ययः वर्तते। वृद्धवत् इति वृद्ध इव इति वृद्धवत्, वृद्ध या वृद्धेन तुल्यम् इति वृद्धवत्। तो वति निर्देशः कामचारस्य वति निर्देशे वाक्यशेषं समर्थयितुं। तो यत्र वति निर्देशः यत्र वर्तते वति निर्देशे तत्र स्वेच्छया वाक्यशेषं समर्थयितुं तत्र उच्यते भवितुमर्हति। ते तथा उशीनरवत् मद्रेषु यवाः, यथा उशीनरदेशे तत्र यवाः उक्ताः भवन्ति तथैव मद्रदेशेपि तथैव यवाः उक्ताः सन्ति इति विषये अत्र कथितं वर्तते। नरवत् मद्रेषु यवाः एव रूपेण तथा निर्देशः वक्तुं शक्यते। उच्यते सन्ति न सन्ति, सन्ति इत्यत्र न सन्ति इत्यर्थः। मातृवद् अस्य कलाः सन्ति न सन्ति, अर्थात् तत्र यः अतिदेशः भवति
तत्र विद्यमानत्वेन न भवति, यथा तो तत्र भावत्वेन भवति, अभावत्वेन भवति। अर्थात उसीवन मद्रेषु यवाः न सन्ति अथवा यूषि युनर्व मद्रेषु यवाः सन्ति एवं मातृवद अस्याः कलाः सन्ति न सन्ति एवं रूपेण एवं विहापि युवा वृद्धवद् भवति वृद्धवन् न भवति एवं वाक्यशेषं समर्थयिष्यामहे। अर्थात एवं विहापि युवा वृद्धवद् भवति अर्थात यथा तत्र युवा वृद्धवद् भवति अर्थात यथा गोत्रः तो वृद्धवद् भवति वृद्धवन् न भवति एवं वाक्य से तत् वृद्धवन् न भवति इति रूपेण वाक्य शेषं समर्थयिष्यामहे। यथा गोत्रे यु प्रत्ययो न भवति एवं प्रागतिक्त्वे अधिकारेऽपि यूनि अपि न भवति एवं रूपेण अत्र विचारः क्रियते। तर्हि का हानि अत्र? अग्रे तत्र भाष्यकारः तस्मिन् विषये विचारयति। अर्थात यदि पुनः तत्र वृद्धवत् इति विषये अनुत्पत्तिः अतिदिश्येत इति विषये किं करणीयं? तद्वक्तव्यं वा न वा वक्तव्यं? तद्वक्तव्यं यद्यपि एतत् उच्यते। अर्थात तद् चेद् एतत् कथनं स्यात् तर्हि तत्र गौरवं स्यात्, अतः एतद् न वक्तव्यम् इत्यर्थः। एकदेशी पुनः कश्चन तत्र तस्मिन् विषये स्वकीयं समाधानम् अपरं समाधानं प्रस्तौति अथवा एतर्हि यूनिलुक एतत् न क्रियते, अर्थात तत्र यूनिलुक सूत्रमेव न क्रियते। तत्र प्रश्नावली कथं तत्र फक् फियोः अन्यतरस्याम् इति तत्र सूत्रस्य का स्थितिः स्यात्? फक् फिवर्ति युवा वा वृद्धवद् भवति इति वक्ष्यामि। तत्रापि उच्यते फक् प्रत्ययः फिय प्रत्ययः, अत्रापि तत्र वृद्धवद् भावः भवति अर्थात गोत्रवद् भावः अत्रापि स्यात्। कथं तर्हि फक् फियोन्नतरस्याम् इति विषये अत्र कैयटः लिखति यून् लुक् इत्यस्मिन् अकृते फक् फियोन्नतरस्य इत्येतदपि तत्र कर्तव्यं न भवति विधेयकार्यस्य अनिर्देशात्। ततश्च गार्ग्याणस्य छात्राः गार्गीयाः गार्गणीयाः इति रूपद्वयं न भवितुमर्हेत्। केवलं तत्र गार्गीयाः इत्येव स्यात्, गार्ग्यायणीयाः इति न स्यात् इति कथनस्य आशयः। फक्फिय अत्र फक्फियवर्ती युवा वा वृद्धवद् भवति इति वक्ष्यामि इति विषये तत्र कैयटः लिखति अत्र वर्ती इत्यस्य किं तात्पर्यं? तर्हि वर्तनं वर्तः, फक्फियोः वर्तः इति फक्फियवर्तः, फक्फिय वर्तते यस्मिन् यूनि सा वा वृद्धवद् भवति एवं रूपेण तस्य व्याख्यानं कृतः। अर्थात फक्फिय वर्तः विद्यते यस्मिन्, वर्ता नाम स्थिति सत्ता, तत् फक्फियोः उत्पत्ति पक्षे अनुत्पत्तिरिति द्वैरूपे सिद्धिः। एकदा यदा फक्फियोः उत्पत्तिर्भवति तर्हि फक्फिय विषयकः तत्र प्रयोगः स्यात्, अपरे पक्षे तथा अनुत्पत्तिः भवति तर्हि रूपद्वयस्य सिद्धिः स्यात्। अर्थात गार्गाय तत्र रूपद्वयं स्यात्। किं रूपद्वयं स्यात्? एकदा गार्गायणीयाः इति स्यात्, एकदा गार्गीयाः इति स्यात्। अत्र अग्रे भाष्यकारः कथयति यदा तर्हि न वृद्धवत्, यदा वृद्धवत् भावः न भवति तर्हि एते प्रयोगाः ये पूर्वं दर्शिताः तेषां का गतिः स्यात्? यतो हि तत्र गर्गस्य गोत्तापत्रं गार्ग्यः, गार्ग्यस्य युवापत्यं गार्ग्याणः इति भवति। तेन गार्ग्याणानां समूहः इति विषये तत्र भूयप्रत्ययः अत्र कथितः वर्तते। तत्र गोत्रोक्षोष्ट्रो रभ्र इति सूत्रेण एवमेव गार्ग्याणानां किञ्चित् गार्गायणकम् अत्र भूयप्रत्ययः इदमर्थे गोत्रचरणात् भूय इति सूत्रेण कथितः। एवमेव गार्गायणः भक्तिरस्य इति विषये गोत्रक्षत्रियाख्येभ्यो बहुलं भूय इति सूत्रेण भूय प्रत्ययः कथितः। अत्र वृद्धवद् भावादेव एते प्रत्ययः भवन्ति। तर्हि अत्र गोत्राशयः भूय तत्र न भवितुमर्हेत्। यदा अत्र
अनुत्पत्तिर्भवति इति विषये उच्यते एवं रूपेण। तदा उच्यते यदि पुनः युवा वृद्धवत् इत्यनेन अर्थः अतिदिश्येत प्राग्दिव्यतः अधिकारे योनः वृद्धवद् अर्थो भवति। अत्र पुनः तत्र प्रकारान्तरेण कश्चन एकदेशी इत्यनेन वक्तव्यं, यतोहि यदा भाष्य विचारः प्राचलत् तस्मिन् समये अनेके शिष्याः आसन्। ते शिष्याः स्वबुद्ध्या तत्र अनेकानि समाधानानि तत्र प्रस्तुवन्ति स्म। तेषामपि उल्लेखः भाष्यकारेण कृतः वर्तते। तदेव भाष्यम् एकदेशी भाष्यं कथ्यते, यस्य अन्यत्र तत्र सिद्धान्ततया विरोधः भवति कृत्वा तत् भाष्यम् एकदेशी भाष्यं कथ्यते। एवं रूपेण तत्र नागेशेन सर्वत्र तादृशः विचारः कृतः वर्तते। तो यदि पुनः वृद्धवत् इत्यनेन अर्थात् दिश्येत प्राग्दिव्यत्वाधिकारे यूनः वृद्धवत् अर्थो भवति। अर्थात् युवा विषये यदा वृद्धवत् भावः अर्थातिदेशः भवति चेत्, यतोहि तत्र कार्यातिदेशमादाय तस्य प्रत्याख्यानं कृतं तत्र कैयडेन। अत्र भाष्यकारः पूर्वं तत्र अनुत्पत्तिरूपः अतिदेशः अनन्तरम् अर्थातिदेशविषये उच्यते। वृद्धवत् इत्यनेन अर्थः अतिदेश्यते, अर्थस्य अतिदेशः भवति। प्राग्दिव्यति अधिकारे यूनः वृद्धवद् अर्थो भवति। यथा तत्र प्राग्दिव्यति अधिकारेपि यूनः अर्थात् युवापत्यार्थे यः प्रत्ययः भवेत् तस्य वृद्धवत् अर्थात् गोत्रवत् अतिदेशः भवेत्। अत्रापि किमपि तत्र विचारणीयं भवति। अर्थात् तद् वक्तव्यं यद्यपि एतत् उच्यते, अर्थात् तद् वक्तव्यं यद्यपि एतत् उच्यते अर्थात् एषः वक्तव्यः इत्यर्थः। अथवा एतर्हि योनिलुक् एतन्न करिष्यते अर्थात् देशेनैव कार्यं स्यात् तर्हि योनिलुक् इति सूत्रस्य आवश्यकता एव न स्यात् उच्यते। पुनः अत्र फक्फियोन्यतरसम् इति सूत्रस्य का गतिः स्यात् उच्यते। फक्फियवर्ति युवावार्थो वा वृद्धवत् भवति इति वक्ष्यामः। यदि तर्हि न वृद्धवत् तदा गार्ग्याणानां समूहः गार्ग्याणकं, गार्ग्याणानां किञ्चित् गार्ग्याणकं, गार्ग्याणो भक्तिरस्य गार्ग्याणकः। अत्र गोत्राश्रयः भूयि न स्यात् यदि चेत् अत्र युवा वृद्धवत् भावः न क्रियते इति एते तत्र विचाराः पुनः प्रस्तुताः सन्ति। फलतः भाष्यकारः यत् समाधानं तद्विषये विचारश्च तत्र एकदेशी विचारकैः विहितं वर्तते, तस्मिन् विषये सिद्धान्ततया वक्ति भाष्यकारः। एवं तर्हि राजन्याद् भूय मनुष्याच्च ज्ञापकं लौकिकं परम् इति वार्तिकम्। इति वार्तिकविषये भाष्यकारः विचारयति यदयं भूय विधौ राजन्य मनुष्ययोर्ग्रहणं करोति। अत्र तेन किं ज्ञापयति आचार्यः लौकिकं परं गोत्रग्रहणम्। लौकिकं परं गोत्रग्रहणम् इत्यस्य तात्पर्यं किं वर्तते? अर्थात् लोके यत्र यः गोत्र शब्देन गृह्यते तस्य ग्रहणं भवति। अर्थात् पारिभाषिकं गोत्र शब्दस्य ग्रहणं न भवति, अपि तु लौकिकस्य गोत्र शब्दस्य ग्रहणं भवति। लौकिकं परं गोत्रग्रहणं युवा च लोके गोत्रम् इत्युपचर्यते। यो विषये लोके तत्र गोत्रम् इत्युपचर्यते। अर्थात् यः यत् युवापत्यं वर्तते तत्रापि गोत्र इत्यस्य यत् एवं कथ्यते अयं माणवकः अस्माकं गोत्रे वर्तते। अत्र अस्माकं गोत्रे वर्तते इति विषये गोत्रशब्दः लौकिकः गोत्रशब्दः प्रयुक्तः वर्तते। अवत्यं पौत्र प्रभृति गोत्रं जीवद्वंशे युवा इति सूत्राभ्यां विहितं यत् वर्तते गोत्रापत्यं युवापत्यं रूपेण पारिभाषिकं तस्य विषये अत्र ग्रहणं नास्ति इति अत्र उच्यते। यदा अत्र उदाहरणमपि दत्तं वर्तते भगवता भाष्यकारेण किं गोत्रोऽसि माणवक, हे माणवक तव गोत्रं तव
गोत्रः कः वर्तते सः कथयति गार्ग्यायणः। आम तत्र गर्गस्य युवापत्यं वर्तते एवं रूपेण तत्र वर्ते एवं रूपेण सः वदति। किं गोत्रोऽस्ति माणवकः वात्स्यायनः अत्र प्रयोगद्वयम् अत्र दत्तं वर्तते, अर्थात् तादृशः अत्र उपचारात् भवति। एतस्मिन् विषये कैयटग्रन्थः अवलोकनीयः वर्तते। किं विचारयति कैयटः? कैयटः कथयति यदयं भूय विधौ राजन मनुष्योर्ग्रहणं करोति इति प्रतीकमादाय प्राग्गोत्र संज्ञायाः गोत्रे कुञ्जादिभ्यः इत्यतः गोत्रग्रहणानुवर्तनात् शास्त्रीय गोत्राभिधायिनौ राजन मनुष्य शब्दौ ततश्च गोत्रग्रहणेनैव ताभ्यां भूयः सिद्धत्वात् किं पुनः तयो ग्रहणम्। अत्र कथं व्यर्थता भवति, ज्ञापकत्वं कथं जायते। यदा प्राग्गोत्र संज्ञायाः प्रागेव गोत्रे कुञ्जादिभ्यश्च इति सूत्रे तत्र गोत्रशब्दस्य ग्रहणं वर्तते। तस्मादेव गोत्रग्रहणस्य अनुवृत्तिः स्यात्। तो शास्त्रीय गोत्राभिधायिनौ यत् राजन्यमनुष्य शब्दो अत्र गृहीतो वर्तते तस्य गोत्रग्रहणेन ताभ्यां भूयः सिद्धत्वात् किं पुनः तयो ग्रहणं कृतं वर्तते। अतः तौ अवशब्दौ व्यर्थी भूय एतत् कल्प्यते यत् लौकिकं परं गोत्रग्रहणं भवति। अत्र राजन मनुष्य शब्दो च लौकिके प्रयोगे जाति विशेषवाचिनो वर्तेते। राजन इति शब्दः, राजन इत्युक्ते यः क्षत्रियः व्रतस्य ग्रहणे, मनुष्य इत्युक्ते मनुष्यजाति विशेषः गृह्यते। राजन इति राजन्य जाति विशेषः, मनुष्यत्वेन मनुष्यजाति विशेषः। लोके प्रयोगे जाति विशेषवाचित्वात् लौकिक गोत्राभिधानौ एतौ न भवतः इति तत्र तयोः अत्र ग्रहणं भवति। लौकिकं च गोत्रम् अपत्यमात्रं, लौकिकं च गोत्रं कथं भवति, अपत्यमात्रं। यत्किमपि अपत्यं वर्तते तत्सर्वमपि गोत्रपदेन गृह्यते। तेन अनन्तरापत्यं, गोत्रापत्यं, युवापत्यं सर्वेषामपि तत्र अपत्यपदेन ग्रहणं भवति। परमिति अपत्याधिकारात् उत्तरम् इत्यर्थः। तो लौकिकं परम गोत्र ग्रहणं, तत्र परम इति शब्दस्य किं कः अर्थः तदा उच्यते यत्र अपत्याधिकारः वर्तते तस्मात् परम यत्र गोत्रग्रहणं तद् गोत्रग्रहणं तत्र लौकिकं भवति इति। अत्र युवा च लोके गोत्रम् इति उपचर्यते। अत्र उपचर्यते शब्दस्य किं तात्पर्यं? तत्र कैयटः कथयति व्यवह्रियते, अर्थात् तत्रापि गोत्र इति व्यवहारः भवति इति तात्पर्यम्। अत्र द्योतकारस्य भूयान् विचारः वर्तते, किन्तु अत्र तस्य विस्तरेण विवेचनात् तस्य विचारः न क्रियते। साम्प्रतम् अग्रे भाष्यग्रन्थस्य यः विचारः सः विचारः अस्माभिः प्रस्तूयते यत् यद् एतद् ध्याप्यते औपगेः यूनः छात्राः उपगवीयाः गोत्राश्रयः इयः गोत्रे इति अणप्राप्नोति। औपगवेः यूनः छात्राः उपगवीयाः इति भवति। अत्र गोत्राश्रयः इयः गोत्र इति इत्यण, अर्थात् इयस्य इति सूत्रेण अत्र अणप्रत्ययस्य प्राप्तिः भवति। उच्यते अग्रे सामूहिकेषु ज्ञापकम्। यदि तत्र अत्र सामूहिकेषु ज्ञापकं भवति, सामूहिकेषु ज्ञापकं भवति इत्यस्य तात्पर्यं समूह विषये तत्र ज्ञापकं भवति। अत्र यथा गार्ग्यायणानां समूहः इति विषये अत्र भूमिप्रत्ययः भवति। एतस्मिन् विषये उच्यते यदि सामूहिकेषु ज्ञापकं तर्हि गार्ग्याणानां किञ्चित् गार्ग्याणकं, गार्ग्याणो भक्तिरस्य इति गार्ग्याणकः अत्र गोत्राश्रयः भूयः न भवितुमर्हति। केवलं गार्ग्याणानां समूहः इति गार्ग्याणकम् इत्येव स्यात्। उच्यते भूय विधौ ज्ञापकम्। अत्र भूय विधौ अर्थात् भूय विषये यत्किं भवेत् तत् सर्वत्र गोत्रवद्भावः भवति। तेन गार्ग्यायणानां समूहः गार्ग्यायणकं, गार्ग्यायणानाम् इदं गार्ग्यायणकं, गार्ग्यायणो भक्तिः अस्य गार्ग्यायणकः
अत्र सर्वत्र भूय प्राप्नोति इति अत्र विचारः भवति। अतएव अत्र उच्यते भूय विधौ ज्ञापकम्। उच्यते भूय विधौ ज्ञापकम् यदि उच्यते तर्हि अन्यत्र दोषः। कुत्र दोषः? यथा शालङ्कैर्यूनः छात्राः शालङ्काः। अत्र किं स्यात्? अत्र इयश्च इति सूत्रेण गोत्र विषये अणप्रत्ययस्य प्राप्तिः न स्यात्, तेन शालङ्की एव रूपं स्यात्, शालङ्काः इति न भवितुमर्हति। तर्हि किं करणीयम्? उच्यते अस्तु तर्हि अविशेषेण, अर्थात् सामान्येन तत्र सर्वत्र भवति। तदा उच्यते यदा सामान्येन इत्थम् उच्यते तर्हि औपगवेः यूनः छात्राः उपगवीयाः इत्यस्य कथं स्यात् सिद्धिः इत्यः प्रश्नः भवति। उच्यते अत्र गोत्रेण इयं विशेषयिष्यामः। अर्थात् इय इति प्रत्ययः भवति, इय इति यश्चित् सूत्रं वर्तते तत्र गोत्रे इति विशेषण, गोत्रे य इय विहितः तस्मात् तत्र अण् प्रत्ययः भवति। एवं यदा विचारः क्रियते तदा कुत्रापि दोषः न भवति। तो इत्थम् अत्र इयश्च इति सूत्रे विचारः सञ्जातः। अत्र कैयटस्यापि कश्चन तत्र शोभनः विचारः प्रस्तुतः वर्तते, तद्विषये उच्यते। तत्र कैयटः शालङ्केः इति प्रतीकमादाय किञ्चित् विवेचयति। शलङ्कोः अपत्यम् इति विग्रहे बहुवादेः आकृतिगणत्वात् अत्र इय प्रत्ययः भवति बहुवादिभ्यश्च। अग्रे तत्र पैलादिषु शालङ्क शब्दपाठात् निपातनात् शलङ्कादेशः तत्र भवति। तेन अतएव तत्र निपातनात् गोत्रेपि नडादिभ्यः फक् इति सूत्रेण यः फक् भवति तस्य इय न भवति। तो फक् यतोहि नडादिभ्यः फक् इति सूत्रेण फक् प्रत्ययेन तत्र इय प्रत्ययस्य बाधा न जायते। ततो यूनि फक् भवति, यतोहि अत्र इय प्रत्ययः भवति। अत्र ययोश्च इति सूत्रेण अत्र यूनि फक् प्रत्ययः भवति। तस्य पैलादित्वात् अत्र लुकि कृते इयन्तं यूनि वर्तते गोत्राश्रयः इयश्च इति सूत्रेण अत्र अण् न प्राप्नोति। एवं रूपेण शालङ्के इत्यस्य सिद्धिः कृता वर्तते। गोत्रेण इय इत्यपि विषये न कैयटः प्रतिपादयति। गोत्रादिभ्यो गणवादिभ्यः गोत्रे इत्यत्र गोत्रग्रहणेन पौत्रप्रभृति गोत्रमेव गृह्यते। गोत्रप्रत्यानुवादेन अत्र अण् विधीयते। कर्णादिभ्यः गोत्रे यः प्रत्ययः विहितः तदन्तेभ्यः अण् प्रत्ययः भवति, तस्य अर्थः भवति। कर्णवादयश्च गर्गादिषु पठिताः, तत्र च गोत्रपदस्य अनुवृत्तिर्भवति। अपत्याधिकारे च गोत्रग्रहणादेव शास्त्रीयं गोत्रम् अत्र गृह्यते। तत्र लौकिकं गोत्रं न गृह्यते। यथा पूर्वमेव उक्तं वर्तते यत् लौकिकं गोत्रं गोत्र विषये ये प्रत्ययः तेभ्यः प्रत्ययेभ्यः परम् अर्थात् तत् अपरे स्थले तत्र भवति। तो एवं इयश्च इत्यनुग्रहणं तस्यैव वर्तते। तेन गोत्रे यः इय प्रत्ययः विहितः तदन्तात् अण् विधीयमानः शालाङ्किर्भविष्यति, किन्तु औपगवेः न भविष्यति। अत्र प्रश्नः भवति औपगवि शब्दे अनेन सूत्रेण तत्र इयः लुक् स्यात्। उच्यते नैष दोषः पूर्वमेव अस्य उदाहरणस्य प्रत्याख्यानात् अन्यथा सिद्धत्वात् इत्यभिप्रायेण एतस्य कथनं वर्तते। एवं रूपेण अत्र कश्चन विचारः अत्र कैयटेन विहितः वर्तते। एवं रूपेण एतस्य सूत्रस्य भाष्यदृष्ट्या कैयटदृष्ट्या सम्पूर्णं व्याख्यानम् अत्र सञ्जातम्। अतः अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।